ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् षोडशं दशकम् नरनारायणावतारवर्णनम् दक्षयागवर्णनम् च। दक्षो विरिञ्चतनयोऽथ मनोस्तनूजाम् लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणं नरसखं महितानुभावम्। यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिगाश्रममध्यवात्सीः। शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्यांगना परिवृतं प्रजिघायमारम्। कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वाम् भीतस्त्वयाथ जगदे मृदुहासभाजा। भीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसन्द्विहजुषध्वमिति ब्रुवाणः। त्वौ विस्मयेन परितस्तुवतामथैषाम् प्रादर्शयस्व परिचारककातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीन्ताम्। दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोऽन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्धस भवत्तनुमेव शर्वम् यज्ञे च वैरपि शुने स्वसुताव्यमानीत्। क्रुद्धेशमर्दितमकः स तु कृत्तशीर्षः देवप्रसादितहरादत्थलब्धजीवः। त्वत्पूरितक्रतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। इति श्रीमन्नारायणीये नरनारायणावतारवर्णनम् दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा। अन्यासु नीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गता भूत्।
अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तम् दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षेपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसाम् त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चननिष्ठितात्मा मानी निरेत्य नगराखिल पञ्चवर्षः सन्दृष्टनारद निवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्णहृदयेन नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनाः क्रमवर्धितेन निन्द्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत्करुणार्द्रचेताः त्वद्रूपचिद्रसनिलीनमतिः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तम् दृग्भ्यान्निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथा दरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्यूचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनोक्त्या शान्त्या प्रसन्न हृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वम् वातालयाधिपनिरुन्धिममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टादशं दशकं पृथुचरितवर्णनम् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम तद्दोषौ व्यथितमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत् पापोऽपिक्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनाहि वेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः
तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता दथोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुत भाविभूरिवीर्यः वेनार्त्या कपलित सम्भक्तन् धरित्रीम् आक्रान्तान् निज धनुषा समामकार्षीः भूयस्तान् निज कुलमुख्यवत्सयुक्तैः देवाद्यै समुचित चारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुदुहस्त्वम् आत्मानै यजति मखैस्त्वयित्रिधामन् आरब्धे शततमवाजि मेधयागे स्पर्धालुशतमखयेत्य नीच वेषः हृत्वाश्वन्तवतनयात् पराजितो भूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौतं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वम् दत्तत्तौ वरमुपलभ्य भक्तिमेकां गंगां ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठा सनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवतीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्तवन् जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मताययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसान्दावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा
अवाप्य कान्तान्तनयामहीरुहाम् तयारमध्वन्दशलक्षवत्सरीम् सुतोस्तु दक्षो ननु तक्षणा च माम् प्रयास्यथेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् क्रुद्धा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यताम् त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविध त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ 20तमं दशकम् ऋषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूरिषभाभिधानः आलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकीभृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मन्न जनाभवर्षे यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन त्व्यदधाः सुवर्षम् जितेन्द्रदत्ताङ्कमनीञ्जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनस्तत्र शतन्तनूजान् एषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरा न वान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलाद् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपं तवाहृताङ्कः कुटकाचले त्वं तापान् ममापाकुरुवातनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम 20तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ 21तमं दशकम् जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम्
मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रयित्वाम् भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिर्षिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिम् भगवन् भवन्तम् वर्षे प्रतीचिललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रघृष्टघनबृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेकरूपमयि शाल्मलइन्दुरूपम् द्वीपे भजन्ति कुशनामनि वह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयं च शाखे त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी
गुरोर्गिराकाननमेत्य दृष्टवान् सुधृष्टशीलाङ्कुलटां मदाकुलाम् स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक्त्वत् स्मृतिवासनाबलात् जुहाव नारायणनामकं सुतम् दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः क्यु विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्या विहिता व्रतादयः पुनन्ति पापन्न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनम् दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं इति प्रभो त्वत्पुरुषा बभाषिरे इति ऋतैर्याम्य भटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् शिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानन्नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकम् दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यधितसर्गविवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथताञ्च वधूमसिक्नीम् तस्यात्मजा स्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापम् भक्तोत्तमस्त्वृषिरनुग्रहमेव मेधि षष्ट्या ततो दुहितृभिः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वचैत्रः
प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसः प्रभावात् लब्ध्वैकपुत्रमथ तत्र हति सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चन विधौ नृपतिन्ययुङ्क्त स्तोत्रञ्च मन्त्रमपि नारदतोऽथ तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य दिरोदधाथ त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिम् तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदन्ते त्वत्सेवनेन दितिरिन्द्रवधोत्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।